डियर स्टूडेंट, साहित्यम कंपटीशन क्लासेस यूट्यूब चैनल पर आपका स्वागत है। ईएमआरएस पीजीटी संस्कृत का जो है क्वेश्चन पेपर विद आंसर यहाँ पर दिया गया है। आइए देखते हैं एक क्रम से। ईएमआरएस पीजीटी संस्कृत 2023 क्वेश्चन पेपर। भगवद गीतानुसारम कीदृशाः जनाः कृष्णं न भजन्ते स्वार्थिनः। स्वार्थी लोग जो है कृष्ण का भजन नहीं करते हैं। यस्य नास्ति स्वयं प्रज्ञा शास्त्रः तस्य किं करोति सूक्तिरियं कस्मिन् ग्रंथे उद्धृता चाणक्य नीति है। कामेन क्रोधो विजायते अस्मिन् वाक्ये रेखांकिते पदे सम्यक विभक्तिं प्रयोजय। कामात् क्रोधो विजायते। भवितव्यानां द्वाराणि भवन्ति सर्वत्र अभियान शाकुन्तलं वरं विरोधोपि समं महात्मभिः किरातार्जुनीयं विवेकभ्रष्टानां भवत् विनिपातः शतमुखः नीति शतकं सर्वः सर्वं न जानाति मुद्रा राक्षस से लिया गया है। अधो लिखितं वाक्यं बहुवचने परिवर्तयत्। उद्याने खगः कूजति उद्यानेषु खगाः कूजन्ति बहुवचने परिवर्तयत्। न हि प्रियं प्रवक्तुमिच्छन्ति मृषा हितैषिणः अस्यां सूक्त्यां कस्य वर्णनं कृतं हितैषी। कर्मवाच्ये परिवर्तयत्। श्रीकृष्णः पार्थेन जयद्रथं घातयति। इसका कर्मवाच्य में श्री कृष्णेन पार्थेन जयद्रथः घात्यते। श्रीकृष्णेन कथितं यदा मनुष्यः सर्वान् मनोगतान् कामान् प्रजहाति तदा सः स्थितप्रज्ञः उच्यते। उचित वाक्यः चित्वा रिक्त स्थानं पूरयत्। सर्वान् मनोगतान् कामान्। प्रस्तावना। नाटकस्य आरम्भपूर्वं यस्मिन् नटी विदूषकः परिपार्श्वक वा सूत्रधारेण सह वार्तालापं कुर्वन्ति। नाट्ये जनान्तिकम् इत्यस्य प्रयोगः एतत् विशिष्ट जनान् श्रावयितुम् एव भवति क्रियते। यस्मिन् एकः प्रथम श्रेण्याः पात्रः द्वितीयश्च निम्न श्रेण्याः भवति यस्मिन् च संस्कृत प्राकृतयोः द्वयोः अपि भाषयोः प्रयोगः क्रियते एतत् संकीर्ण विस्कम्भकः कथ्यते। कथा वस्तुनः द्वौ भेदाः सन्ति। एनईपी 2020 इत्यस्यां करियर मैनेजमेंट एंड प्रोग्रेशन सीएमपी इत्यस्य प्रावधानं कस्यार्थं कृतं। शिक्षकानां पदोन्नति वेतन वृद्धि माध्यमेन प्रोत्साहनार्थम्। एकस्याः प्रभावकारी भाषा कक्षायाः सर्वाधिकं महत्वपूर्णं लक्ष्यं विद्यार्थीनां कृते कस्य अवसर प्रदानं भवति। वार्ता विनिमय। एकस्मिन् वस्तुस्थितेः शब्दैः चित्रणं क्रियते यथा किम् अभवत् कदा अभवत् कुत्र अभवत् कार्यकलापस्य उद्दीपनं किम् आसीत् कार्यस्य अन्तः कथम् अभवत् इत्यादि परियोजना कार्यं कथ्यते। मानवेषु प्रथम भाषा विकासः साधारणतया संज्ञानं जायते। अष्टम कक्षायाः एका अध्यापिका छात्रान् एकं पुस्तकं पठितुं निर्दिशति। तदनन्तरं सा छात्रान् समूहेषु विभज्य तस्याः कथायाः मुख्यबिन्दु आधारितम् एकम् अनुच्छेदं लिखितुं कथयति। एवं विधं कार्यं टिप्पणी संकलनं कथ्यते। आईटीआई औद्योगिक प्रशिक्षण संस्थान बीईओ ब्लॉक शिक्षा अधिकारी एमएचआरडी मानव संसाधन विकास मंत्रालय टीईटी शिक्षक पात्रता परीक्षा। एनईपी 2020 इत्यस्मिन् केन्द्रीय विचारणीय विषयेषु व्यावसायिक शिक्षायाः अत्यन्तं महत्त्वं वर्तते। अस्यां विधिक शिक्षा कृषि शिक्षा स्वास्थ्य शिक्षा समाविष्टा। अस्या चौर कर्म शिक्षा न समाविष्टा। एनईपी 2020 इत्यनुसारं पर्यावरण शिक्षायाः समाविष्ट विषयेषु अपशिष्ट प्रबंधन प्रदूषण सामुदायिक कार्यक्रमाः वन्यजीव संरक्षणं न वर्तते। एका शिक्षिका छात्रान् पाठयितुं गृहात् विविध वस्तूनि यथा स्थाली चमसः भाण्डानि क्रीडनकानि यात्रापत्रकानि पुस्तकानि इत्यादीन् आनयति। अनेन छात्राः शब्दावल्याः शब्दानां वास्तविक व्यवहारस्य च मध्ये सम्बन्धं स्थापयित्वा अध्ययनं कुर्वन्ति। एतत् शिक्षणविधिः प्रदर्श सामग्री कथ्यते। एतत् शिक्षणविधिः प्रदर्श सामग्री कथ्यते। एनईपी 2020 इत्यनुसारं छात्राणां गुणवत्तापूर्णाधिगमार्थम् उपयुक्त संसाधनेषु प्रौद्योगिकी छात्रेभ्यः संवाद स्थानं प्रयोगशालायाः आपणम् आवश्यकं न वर्तते। साहित्य दर्पणस्य साहित्य दर्पणकारस्य मतानुसारं कीदृशं वाक्यं काव्यम् उच्यते यत् वाक्यं रसात्मकं भवति। संस्कृत काव्यशास्त्रे आचार्यैः काव्यप्रयोजन विषये गहन विचार मंथनं कृतम्।
आचार्य मम्मटानुसारम् अधोलिखितेषु किं काव्यप्रयोजनं न अस्ति दुष्प्रवृत्तिसंवर्धनम् मूषिका अजाद्यतष्टाप् पचन्ति उगितश्च गौरी सिद्धगौरादिभ्यश्च ब्राह्मणी सारंगवाद्ययोः मीन वैनतेयः ढक् प्रत्यय रूपवान मतुप चेयम यत् प्रत्यय बिहस्य ल्यप आयुर्घृतम शुद्धा सारूपा लक्षणा गौर्यम गौरी साध्यवसाना लक्षणा कुंता प्रविशन्ति उपादान लक्षणा गंगायाम घोषः लक्षण लक्षणा साहित्य दर्पणे अनुप्रासालंकारस्य कतिभेदाः प्रतिपादिताः पंच काव्य प्रकाशे अभिधाशक्ति प्रसंगे प्रतिपादितं यत् यदि केवलं व्यक्तौ संकेत ग्रहः स्वीक्रियते तर्हि कतिपय दोषाः जायन्ते एतेषु दोषेषु व्यभिचारः विषय विभाग प्राप्तिः आनन्त्यः अस्पष्टता दोषस्य गणना न क्रियते काव्य प्रकाशे अभिधाशक्ति प्रसंगे प्रतिपादितं यत् यदि केवलं व्यक्तौ संकेत ग्रहः स्वीक्रियते तर्हि कतिपय दोषाः जायन्ते एतेषु दोषेषु व्यभिचारः विषय विभाग प्राप्तिः आनन्त्यः अस्पष्टता दोषस्य गणना न क्रियते मम्मटाचार्येण काव्य प्रकाशे ध्वनेः कति भेदाः प्रतिपादिताः 51 साहित्य दर्पणे अतिशयोक्तिः इत्यलङ्कारस्य लक्षणम् अस्ति सिद्धत्वे ध्यवसायस्य अतिशयोक्तिर्निगद्यते उपर्युक्त लक्षणे अध्यवसायः इत्यस्य पदस्य को अर्थः अस्ति विषयिणः विषय निगरेणाद् भेद प्रतिपत्तिः नाट्यशास्त्रकारेण प्रतिपादितं यत् न हि रसादृते कश्चिदर्थः प्रवर्तते रस प्रक्रियायां कस्य स्थायी भावस्य गणना न क्रियते मात्सर्यः यस्मिन् अलंकारे सादृश्यात् अन्य वस्तुनः निश्चयात्मक ज्ञानं भवति तच्च ज्ञानं कवेः प्रतिबोधितं भवेत् अयम् अलंकारः कथ्यते भ्रांतिमान् तमः गुरुवर्णकं सत्वं प्रकाशकम् इष्टं च गुणवृत्तिः प्रदीपवत् रजः उपष्टम्भकम् सांख्यकारिकायां त्रीणि प्रमाणानि प्रत्यक्षः अनुमानम् आप्तवचनं प्रतिपादितानि एतेषु प्रमाणेषु उपमान प्रमाणस्य गणना न क्रियते सांख्य दर्शनेन दुःखत्रयः स्वीकृतः एतेषु दुःखेषु आध्यात्मिकं दुःखं कीदृशं वर्तते शारीरिकं मानसिकं च दुःखम् साहित्य दर्पणे संदेहालंकारस्य त्रयः भेदाः निगदिताः इमे भेदाः सन्ति शुद्धः निश्चयगर्भः निश्चयान्तश्च येषु भेदेषु शुद्धस्य किं लक्षणम् अस्मिन् भेदे वर्णनस्य समाप्तिः संशय एव भवति अस्मिन् भेदे वर्णनस्य समाप्तिः संशय एव भवति तर्कभाषायां शब्द प्रमाणस्य लक्षणं प्रतिपादितम् आप्तवाक्यं शब्दः अत्र आप्तशब्दस्य कः अभिप्रायः अस्ति यथा भूतार्थस्योपदेष्टा पुरुषः इंद्रियार्थयोस्तु यः सन्निकर्षः साक्षात् कार्यप्रमा हेतु स षड्विधः कथितः येषु हेतेषु कः न गण्यते सुख दुख संभावः भगवद्गीतानुसारं योगिनः अंतःकरणेन केवलैरिन्द्रियैरपि च कस्मै कर्म कुर्वन्ति आत्मशुद्धये वेदान्तसारे श्रद्धा गुरुपदिष्ट वेदान्तवाक्येषु विश्वासः ज्ञायते अर्थ परिवर्तनस्य दिक्षु भाषा विज्ञानानुसारम् अधोलिखितेषु अर्थ विस्तारः अर्थ संकोचः अर्थोत्कर्षः अर्थ विस्मरणं न गण्यते काम्यानि स्वर्गादिष्ट साधनानि निषिद्धानि नरकाद्यनिष्ट साधनानि नित्यानि आकरणे प्रत्यवाय साधनानि नैमित्तिकानि पुत्रजन्माद्यनुबन्धीनि लौकिक संस्कृत भाषा वैदिक संस्कृत भाषायाः परिवर्तितं रूपम् अस्ति हर्षवर्धनः प्रियदर्शिका मुरारिः अनर्गराघव शक्तिभद्रः आश्चर्यचूड़ामणि वत्सराजः त्रिपुरदाः मैक्स मूलर मोक्ष मूलर गोडाउन गोदाम अत्र ध्वनि परिवर्तनस्य भ्रामक व्युत्पत्तिः कारणं मन्यते अत्र ध्वनि परिवर्तनस्य भ्रामक व्युत्पत्तिः कारणं मन्यते चूरादिभ्यः धातुभ्यः ऋच प्रत्ययः भवति ऋच प्रत्ययस्य ऋकारस्य इति संज्ञायाः प्रयोजनं प्रत्ययोऽयं ऋत् अस्ति इति कारणात् इकारस्य वृद्धेः निमित्तं भवति भाषायाः उत्पत्ति विषये ध्वन्यनुकरण सिद्धान्तः प्रतिभा सिद्धान्तः संकेत सिद्धान्तः आत्मसंतुष्टि सिद्धान्तः प्रचलितः नास्ति आत्मसंतुष्टि सिद्धान्तः प्रचलितः नास्ति
गर्गान् शतं दण्डयति वाक्यमेतत् अकथितं च सूत्रस्य उदाहरणम् अस्ति। दिवादिभ्यः धातुभ्यः स्यन् विकरणस्य प्रयोगः क्रियते। दिवादिभ्यः धातुभ्यः स्यन् विकरणस्य प्रयोगः क्रियते। येनांग विकारः इत्यस्य सूत्रस्य उदाहरणम् अक्षराकारः पादेन खञ्जः करणेन बधिरः अच्छिकार्मस्य नास्ति। पिता मात्रा इस सूत्रस्य अर्थः मातृपितृ च सुबन्तयोः पितृशब्दस्य वैकल्पिकः एकशेषः भवति। नलोपो नयः इत्यस्य सूत्रस्य अधोलिखितेषु अब्राह्मणः अस्ति। भूधातोः लुट् लकारे उत्तमपुरुषे भविताश्मे भविताश्वः भविताश्मः रूपाणि भवन्ति। भूधातोः लुट् लकारे उत्तमपुरुषे भविताश्म भविताश्वः भविताश्मः रूपाणि भवन्ति। रुरोध रुरुधतुः रुरुधुः एतान् रुध धातोः लिट् लकारः प्रथम पुरुषः रूपाणि सन्ति। शीर्णः अस्मिन् पदे अक्ता प्रत्ययस्य प्रयोगेण रूप सिद्धिः निष्पादिता। तालिकयोः सम्मेलनं मेलनम् आदिशीन स्थासां द्वितीया विभक्ति सुपूजायां कर्म प्रवचनी रुच्यर्थानां प्रियमाणः चतुर्थी विभक्ति अंतर्धौ येना दर्शनमिच्छति पंचमी विभक्ति। कृष्णं द्रष्टुं याति अस्मिन् वाक्ये तुमुनडौल क्रियायां क्रियार्थायां सूत्रस्य प्रयोगः कृतः। कृष्णं द्रष्टुं याति अस्मिन् वाक्ये तुमुनडौल क्रियायां क्रियार्थायां सूत्रस्य प्रयोगः कृतः। तालिक्योः उचितं मेलनम् अचोयत चेयम यो साकौ कारकः मोश्च योर नाकौ कारकः मोश्च जगन्वान तब्यत तब्यानीयरः एधनीयम्। गुंजति वनांतरम उच्चलिते चंचल चंचरीक चक्रवाले अस्मिन् वाक्ये चंचरीक शब्दस्य भ्रमरम् इत्यर्थः। नलचम्पू इत्यस्मिन् ग्रन्थे श्रुतिशीलः सालङ्कायनस्य पुत्रः अस्ति। नलचम्पू इत्यस्मिन् ग्रन्थे श्रुतिशीलः सालङ्कायनस्य पुत्रः अस्ति। तालिकयोः सम्यक् मेलनं वैराग्यशतकं भर्तृहरिः मेघदूतं कालिदासः सूर्यशतकं मयूरभट्टः चौरपञ्चाशिका बिल्हड़ः। आभीरवंशस्य राज्ञः शिवदत्तस्य एव अपरो नाम शूद्रकः अस्ति। कथनम् एतत् प्रोफेसर कोनो महोदयेन विदुषा गदितम्। नास्ति जीविताद् अन्यद् अभिमततरमिह जगति सर्वजन्तूनाम् इत्यस्याः सूक्त्याः भावार्थः। सर्वे जन्तवः सर्वेषु पदार्थेषु स्वप्राणान् एव महत्त्वं प्रददति। अभिनिविशत पदस्य व्याकरणात्मकस्य परिचयः। अभिनिविशृच लुङ् प्रथम पुरुष एक वचन। अभिनिविशत अभिनिविशत तालिकयोः सम्यक् मेलनं भट्टनारायणः वेणीसंहारः कुमारदासः जानकीहरणं वररुचिः स्वर्गारोहणं भट्टिः रावणवधम्। मृच्छकटिकं रूपकस्य प्रकरणं भेदः अस्ति। गाथा सप्तशती ग्रन्थः प्राकृत भाषायां लिखितः। अभिज्ञान शाकुंतले राजा दुष्यन्तः धीरोदात्तः नायकः अस्ति। 10 रूपकानुसारं धीरोदात्त नायके मात्सर्यं गुणं न विद्यते। ईष्ट प्रवास जनितान्यबलाजनस्य दुःखानि नूनमतिमात्र सुदुः सहानि अस्याः सूक्त्याः भावार्थं स्त्रियः स्वप्रियस्य वियोगेन उत्पन्नं दुःखं कठिनतया सहन्ते। संस्कृत गीत काव्येषु प्रमुख रूपेण ऋतुवर्णनं देव स्तुतिः विरह विषयस्य वर्णनं तंत्र विद्या न क्रियते। वाक्यपदीयं ग्रन्थोऽयं भर्तृहरिः कवेः कृतिरस्ति। शूद्रक विरचितस्य मृच्छकटिकस्य तृतीयाङ्कस्य नाम सन्धिविच्छेदः अस्ति। नाट्योत्पत्ति विषये पुत्तलिका नृत्य सिद्धान्तस्य प्रवर्तकः डॉक्टर पिशल आसीत्। समासप्रयोगस्य वृत्तभागनिवेशस्य च दृष्ट्या गद्यस्य 4 भेदाः सन्ति। कालिदासः कविः आलोचकैः दीपशिखा इति उपाधिना विभूषितः। प्रकरणं रूपकस्य एकः भेदः अस्ति। प्रकरणस्य वृत्तं कविकल्पितं भवति।
गद्य काव्य से प्राचीनतमं रूपम कृष्ण यजुर्वेदे प्राप्यते। बाणोच्छिष्टम जगत सर्वम